चिन्त्यरूपमन्तराय चिन्तनं निरन्तरं वसन्तमेव योगिना तमेकतन्तमेव तं विचिन्तयामि सन्ततं महागणेश पञ्चरत्नमागरेण योग यु व्रष्टभूतिैति सोचिरा सायु व्रष्टभूति मृ भैति जय गणेश जय गणेश जय गणेश पाहि मा जय गणेश जय गणेश जय गणेश जय गणेश देवासुरनमस्कृतम् पूजे सर्वस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेशा तेजस्वी

আমি <laughs> কইতেছি के शरणये तुभके गौरी नारायणि नमोस्तुते सर्वमंगला माता नो पार्वती परमेश्वरो गणेश संग संयुक्त वन्दे वाञ्छितरते विश्वो नाम रूपाभ्याया देवी सर्वमंगला तयो वसं सुप्रणां कूसाम सर्वतो जयमंगला देव रत्नम गुदरुत्ते देवतारकं भजे देवा विद्या क्षेत्रीय बुद्धाव तारे को कर्ण मंडले को राज्य देश के भास वर्तमान काल में बहार विश्वास नाम समस्त स्तिक्षणाय ने हिमं तुरुतु पुष्य मासे कृष्णे पुष्य दश एकादश्याम तिथोवा त्रहर सोम्यवासरे युक्तायाम एवं नमशेशनम शिष्टायाम पुण्यायाम पुनिकारे महापुण्य शुभ ತಸ್ಯ ಪ್ರಭುನೇನಸ್ಥೇ ಪರಸ್ಥವೇಶುರಾ ಲಕ್ಮಣ್ ದ್ವಾರದೇವತಾಭು ಮಂಂಡಬಾಚ್ಯೇ ಉತಾರ್ಶೋ ರಘುನಾಥನ ಪೂಜಾಮಿ ತಮವಜಾಮಿ ತಸ್ಯ ಪುನಃ ಸೇವಕಃ ಪುಷ್ಪಾರ್ಚನಂ ಗೃಹೀತ್ವಾ ಸತ್ಕೂರುಂ ಜಾಯೀತ ಪರಂಪರೆ ಎಲ್ಲ ಗುರುಗಳ ಸಂಗೀತವನ್ನು ಪೂಜೆಯನ್ನ ಶಿಖರ ಮಾಡಬೇಕು ಒಂದು ಭಾಗದಲ್ಲಿ ಗುರುವಿನ ಧ್ಯಾನವನ್ನು ಮಾಡಬೇಕು नमो गुरुभ्यो का नमो प्रेम्य परबाद का भ्यारा आचार्य सिद्धेश्चरबाद का भ्योनो तल्श्मी तो पदिबाद का भ्यारा मारा इनसमारंभाम शंकराचार्यम च्यमाम गुरु परंपराम इनाचल शंकराग्रात्र्यम गुरुरुप्यनम शंकराचार्यम रियंदम इत्यं भ्यारा मिहम

यकाभ्यां समर्पयामि दिक्षाप्राप्तवयस्तादो तपनीय निवाहङ्गतास्या भूषणं ते समर्पये ॐ नमो नारायणाय तृणपादकाभ्या नमः आभरणं समर्पयामि शास्त्रज्ञानसुगन्धेन सकलं भारताचिरम्

शङ्कराचार्यवर्यद्विख्यातस्वामि सद्रोपम् नित्यानन्दम्ख्यातमूर्ते सच्चिदानन्दतीर्थाय गुरवे नमः चिद्घनेन्द्राय गुरवे सीतारामेन्द्रमूर्ते चिद्भोधाय प्रशान्ताय राघवेश्वरमूर्ते रामचन्द्राय गुरवे राघवेश्वरमूर्ते रामयोगीन्द्रगुरवे नृसिंहाय शान्ताय रामभद्राय योगिने राघवेश्वरदेवाय यतीन्द्राय नमो नमः विद्याधनेन्द्रगुरवे रघुनाथाय ते नमः रामचन्द्राय गुरवेद्यास्वरूपिणे

नारायणि नम्र नैनीनयनां भुवाः दिव्यदेवते तिगण्डद्द्वजसुन्दरीति शङ्कमहरिती शशिशेखरवल्लभेति त्रिशस्ते देवप्रायकेषु संस्थिताये तस्ये नमः त्रिभुवनेकगुरुतरुणे श्रुते नमोस्तु शोभा करुणा भालाप्रसुक्ये नस्ये

ಭೆ ಮಾಡಿ ಹಾಗೆ ಸಂಕಲ್ಪ ಮಾಡಿದೆ ಅನುಕೂಲ ಆಗುವಂತಹ ಮಾಡಿ ಉದ್ಯೋಗದಲ್ಲಿ ಸ್ಥಿರತೆ ಮತ್ತು ಔನ್ನತ್ಯವನ್ನು ಅನುಗ್ರಹ ಮಾಡಿ ಇಡೀ ಕುಟುಂಬಕ್ಕೆ ಒಳ್ಳೆಯ ರೀತಿಯ ಅನುಗ್ರಹ ಆಗುವಂತೆ ಮಾಡುವಂತೆ ಪ್ರಾರ್ಥನೆ ಮಾಡಿ ಮಂತ್ರ ಹೇಳಿ ಭವಿಷ್ಯ ಒಳಗೆ ॐ हिरण्यगर्भ समवर्तता ग्रह भूतस्तेजा आसीत सदाधार पृथ्वी इंद्रिया मुते मांग कस्मि देवाया हविशा विदेमा सदग्रहेण महासुरनांजलिसेवां समर्पयामि आनंदमानंदकर्म प्रसन्नम् जानस्तुरुकम् जगतेरुकम् योगिन रमी जंभरोग विद्यम सिद्धम पुरुषों नित्य महान मामी कर्मणा प्रजयाधाने नत्यागे नहीं के अमर दत्तवा नशोल परे नाना कन्ये तंगवायां विप्राजदे तत्क्षयो विषंदी वेदांसा विद्या न सुनिष्टार्था ब्रह्म लोके तु परान्तकाले परामृतात् परिमुच्चन्ति सर्वे पापम् परमेश्व भूतै यत् पुण्डरीकम् पुरमद्य सर्गस्थन् तत्रापि दकरङ्गगनम् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च तस्य कस्य प्रकृतिलेन परः स महेश्वरः काशाय वस्त्रत्युदयम् मङ्गलम् चालुशोभनम् त्रैलोक्यव्याप्तदेहाय युग्ममाच्छादनन्दधे हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदा धार पृथिवीन्द्यामुते माम् कस्मै देवाय हिशा देवा। इदम् फलम् मया देवा स्थापितम् पुरसस्तवाप्तिर्भवेत् जन्मनि जन्मनि सद्गुरवे नमः पूर्णफलम् समर्पयामि नार है, मत मन करोनाशर है मत मन करो श्रीराम भो दुःखोक प्रभु की कैसी के से

पालय